भार्याः दैयज्ञं परिहित्वा क्षत्रो संजातमग्रदः तेन देवा आदयन्त साध्य विषायश्चये यत्पुरुषं सप्तास्यासन्परिधयस्त्री सप्तसमिधः कृताः देवायत्यज्ञन्दन् आभाना अवत्तन्वराशं वशो यज्ञेन यज्ञमहयन्तदेवास्तानि धर्माणि प्रथमान्यासन् ते हनागम् महिमानश्च यत्र पूर्वे साध्यासन्ते देवाः हिरण्यवर्णां हरिणीं सुवर्णानि चतुस्रजां चन्द्राहिरणमयीं लक्ष्मीं जातवेदो महावः काम आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं इन्द्रियं कामश्वं पुरुषानः अश्वभोर्वामृतवत्या भस्तिनाः नप्रमोदिनीं श्रियं देवीं वपये श्रीर्महादेवी दशतां तां स्मितां हिरण्येन प्राकारा मात्रां वृत्तां दर्पयन्तीं पद्मे श्रिता पद्मवाहेणात्तामिहोमं वहे श्रियं चन्द्रां प्रभासा यशसाधनन्ती श्रियल्लोके देवजष्टावधानां तां भक्तिनीं शरणमहं प्रपद्ये अलक्ष्मीर्वेणस्य दान्दामिने आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदविल्वः तस्य फलानि तपसानुदन्तमायाधरायाश्च बाह्या लक्ष्मीः उपरीद्वान्देव सुखकीर्तिश्चमणिना सह प्रातरभूतोऽस्म्याश्रेष्विङ्कीर्तिमध्यन्तदाचमे शुद्धिर्भाषामलां दीर्घामलक्ष्मीं नाशयाम्यहम् अभो दिवसमृत्युञ्जा सर्वान्निन्नतमे गृहाण गन्धद्वारां नराजर्जां नित्यपुष्टां करीषिणे ईश्वरी सर्वभूतानां नामिहोपह्वये श्रियं मनसत्सत्यमासीमहि वसूनां रूपमन्वस्यामहि श्रीहरितायशः कर्तवेन प्रजाभूतामहि संभवकर्तमां श्रियं भोक्षयमे मातरं भक्तमालिने आभूतुर्भुस्निग्धानि चित्रे तपसमे गृहति विचति महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् मृतत्व सत्यं परं ब्रह्म पुरुषं पुरुषपिङ्गल अर्थनेनाविरोधाक्षा विश्वरूपाय वै नमो नमः Thank you.